प्रधानमंत्री मिलिष्यति मिस्र देशस्य द्विदिवसीय यात्रायाः अन्तिमे दिने राष्ट्रपति अलसीसी इत्यमुम् प्रधानमंत्री मोदी हेलियोपोलिस वीराहुति स्मारकं गत्वा प्रथम विश्व युद्धे हुतिंगत वीरभटेभ्यः भारतीयेभ्यश्चापि अर्पयिष्यति श्रद्धांजलिम्। प्रधानमंत्री नरेंद्र मोदी मिस्र देशस्य प्रधानमंत्री मुस्तफा मेडबॉली इत्यनेन सह द्विपक्षीय मेलनम् अकरोत्। द्वयोः देशयोः प्रधानमंत्रिणौ एकस्मिन् गोलमेज सम्मेलने सम्मिलितः अभवताम्। इतः पूर्वम् अभवत् तत्रत्य विमानस्थले प्रधानमंत्रिणः मोदिनः भव्य स्वागतम्। भाजपा अध्यक्ष जेपी नड्डा अद्य तेलंगानायाः करिष्यति यात्रां। केन्द्र प्रशासनस्य उपलब्धिषु नगर कुर्नूल इत्यत्र एकां जनसभां संबोधयिष्यति सः। दिल्ली मुंबई महानगरयोः वर्षाभिः तापमानम् अधोगतम्। तत्रैव पटनायां वर्धमान तापमान कारणात् द्वादश कक्षा पर्यन्तस्य विद्यालयान् एतन्मासस्य 28 दिनांकं यावत् निरोद्धुम् आदेशः। ऋतु विभागेन आगामी पंच दिवसेषु पूर्ववर्ती मध्योत्तर पश्चिमवर्ती भारतस्य केषुचित् भागेषु वर्षाणां संभावना प्रकटिता। ग्रीस देशे एक मासाभ्यंतर एव द्विनिकाय निर्वाचनाय भवति मतदानम्। द्वादश होराणां मतदान काले केवलं एक कोटितोपि अल्पेभ्यः यूनान वासिभ्यः मतं कर्तुम् अधिकारः। सैफ चैंपियनशिप प्रतियोगितायाः उपांत्य चक्रे प्राप्तं भारतम्। क्रीडायाः द्वितीय द्वंद्वे नेपालः 2-0 पराभूतः। नायकः सुनील छेत्री नावरेम महेशः च एकम एकम गोलकं साधितवन्तौ। अभिवादये अहमस्मि हेमलता त्रिभवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः विस्तरेण। सप्तनवत्युत्तरैकोनविंशतिशततमे भारतस्य प्रधानमंत्री मिस्र देशं गतवान् आसीत्। तस्यान्ते इदानीं प्रधानमंत्री मोदी मिस्र देशस्य द्विदिवसीय यात्रायां राजधानी काहिरां प्राप्तवान्। तत्र विमानपत्तने एव तस्य स्वागताय मिस्र देशस्य प्रधानमंत्री मुस्तफा मेडबॉली प्राप्तः, यत्र प्रधानमंत्रिणः अभिनन्दनं पारम्परिकविधिना विहितः गार्ड ऑफ ऑनर इति पुरस्कारेण च सभाजितः। अद्य द्वितीये दिवसे प्रधानमंत्री तत्रत्य राष्ट्रपति अब्देल फतेह अली सीसी इत्यमुम् वरिष्ठमंत्रीन् अपि मिलिष्यति। सः रणनीति परेषु करगलेषु संधिपत्रे च हस्ताक्षरं कुर्यात् इति संभाव्यते। प्रधानमंत्री हेलियोपोलिस शहीद स्मारकं गत्वा प्रथम विश्वयुद्धे हुतिंगतेभ्यः भारतीय सैनिकेभ्यः श्रद्धांजलिम् अर्पयिष्यति। प्रधानमंत्री नरेंद्र मोदी मिस्र देशस्य प्रधानमंत्री मुस्तफा मेडबॉली इत्यनेन सह मिलितवान्। उभौ अपि गंभीर विषयेषु चर्चाम् अकुरुताम्। प्रधानमंत्रिणः मोदिनः स्वागतं विधातुं काहिरा राजधान्यां महान् जनसम्मर्दः स्थितः। प्रधानमंत्री मोदी सर्वैः मिलित्वा प्रेम प्रदर्शनाय आभारं व्यक्तवान्। एतस्य स्वागताय मिस्र देश वास्तव्याः अपि सम्मिलिताः अभवन्। प्रधानमंत्रिणां मोदिनं तत्रत्यैव एका युवती हिंदी भाषायां गीतं श्रावितवती। द्विदिवसीय राजकीय यात्रायां काहिरां प्राप्य प्रधानमंत्री नरेंद्र मोदी स्वकीय औपचारिक कार्यक्रमारब्धवान्। सर्वप्रथमं सः मिस्र देशस्य प्रधानमंत्री मुस्तफा मेडबॉली इत्यमुना सह द्विपक्षीय मेलनम् अकरोत्।
इतः परं द्वयोः देशयोः प्रधानमन्त्रिणौ एकं गोलमेज इति उपवेशनम् अकुरुताम् प्रधानमन्त्रिणः नरेन्द्र मोदिनः एषा मिस्रदेशस्य प्रथमा यात्रा अस्ति। वार्ताक्रमे व्यापार निवेश नवीकरणोर्जा हरित हाइड्रोजन आईटी सूचना प्रौद्योगिकी डिजिटल पेमेंट प्लेटफॉर्म फार्मा इत्यादिषु क्षेत्रेषु सहयोगं वर्धयितुं विस्तरेण वार्ता अभवत्। काहिरा राजधानीम् आगमने प्रधानमंत्री नरेन्द्र मोदी भारतीय समुदायम् अपि मिलितवान्। प्रधानमंत्रिणं मिलित्वा भारतीय समुदायः नवोर्जाम् अनुभूतवान्। मिस्र देशस्य ग्रैंड मुफ्ती डॉक्टर शौकी इब्राहिम अब्देल करीम अल्लम इत्यमुम अपि प्रधानमंत्री मिलितवान्। मुफ्ती संस्कृतिम जनान चान्तरा संबंधेषु चर्चाम कृतवान्। अनेन सहैव प्रधानमंत्री मोदी तत्रत्य अनेकैः प्रबुद्धजनैः मिलितवान्। प्रधानमंत्री मोदी काहिरा राजधान्यां संजात भव्य स्वागत विषये ट्वीट संदेशं कृतवान् यत् मिस्र देशे भारतीय समुदाय द्वारा भव्य स्वागतं हृदयंगतम् अभूत्। तेषां प्रेम सहयोगौ देशयोः दृढ़ संबंध प्रतीकत्वेन स्तः। मिस्र देशीयानां भारतीय परिधाने आगमनम् अपि अस्माकं पारस्परिक सांस्कृतिक सूत्रोत्सव सदृशम् अस्ति। भाजपा दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा अद्य तेलंगाना यात्रायै गच्छति। सः केन्द्र प्रशासनस्य उपलब्धिषु तेलंगाना राज्यस्य नगर कुर्नूल इत्यत्र जनसभां संबोधयिष्यति। तेलंगाना राज्ये वर्षस्य अन्ते विधानसभा निर्वाचनम् अस्ति। विदेश मंत्री डॉक्टर एस जयशंकर उक्तवान् यत् देशे शीघ्रमेव द्वितीय पासपोर्ट सेवा कार्यक्रम आरप्स्यते। एतस्मिन् नवीनम् उन्नतम् ई पासपोर्ट इत्ये उच्च सम्मिलितं भविष्यति। पासपोर्ट सेवा दिवसावसरे संदेश द्वारा सह नागरिकेभ्यः समयेन विश्वसनीयं सुगम पारदर्शी कुशल विधिना च पासपोर्ट एतत् सम्बद्ध सेवाः प्रापणस्य प्रतिबद्धता पुनरामेद्रिता। डॉक्टर जयशंकर उक्तवान् यत् एतेन नागरिकेभ्यः पासपोर्ट सेवानां दक्षतां सूचना विवरणं च सुरक्षितुं करणे सहयोगः भविष्यति। मणिपुरे सुरक्षाबलेन राष्ट्रिय राजमार्ग 2 इम्फाल दीमापुर मार्गे गमनागमन आरब्धम्। एतस्मिन् राजमार्गे अधुना दृढ़ सुरक्षा प्रबंधे आवश्यक वस्तूनां गमनागमनं भविष्यति। राज्ये हिंसान्ते एतस्य राजमार्गस्य कांगपोकपी क्षेत्रं बाधितम् आसीत्। एतन्मध्ये पश्चिमवर्तिनः इम्फाल जनपदस्य आरक्षिणां अर्धसैनिक बलानां च संयुक्त दलेन जनपदे द्वयोः स्थानयोः गवेषणा अभियानं प्रवर्तितम्। एतस्य प्रतिवेदनम् उक्तम् अस्ति यत् अधुना पर्यन्तं 11 शतास्त्राणि प्राप्तानि सन्ति। भारते क्वचित् वर्षा कोप उश्चेत क्वचित् उष्णता प्रकोपः अस्ति। देहल्यां राष्ट्रिय राजधानी क्षेत्रे मुम्बय्यां च वर्षाः भविष्यन्ति। आभिः वर्षाभिः तापमानम् अधोगतम्। ऋतु विभागानुसारेण दक्षिण पश्चिम वर्षाकालः प्राय द्वीपस्य अधिकतरेषु भागेषु भारतस्य च पूर्ववर्ती मध्योत्तर पश्चिमवर्ती भागेषु वर्धितः अस्ति। आगामी 5 दिवसेषु तस्मात् वर्षाणां संभावना विधीयते। आगामी 2 दिवसयोः ओडिशा झारखण्डयोः तीव्रवर्षाणाम् अनुमानम् अस्ति। तत्रैव असम मेघालय नागालैंड मणिपुर मिजोरम त्रिपुरासु जून मासस्य 28 दिनांकं यावत् वर्षाविषये सञ्चेतना सारिता अस्ति। आगामी दिवसयोः देहलीं प्राप्तुं वर्षाकालाय परिस्थितयः अनुकूलाः सन्ति।
तत्रैव पटनायां वर्धमान तापमान कारणात् द्वादश कक्षा पर्यन्तस्य विद्यालयान् एतन् मासस्य अष्टाविंशति दिनांकं यावत् निरोद्धुम् आदेशः प्रवर्तितः। ग्रीस देशे एक मासाभ्यंतर एव द्विनिकास निर्वाचनाय भवति मतदानम्। द्वादश होरानाम मतदान काले केवलम् एक कोटितोपि अल्पेभ्यः यूनान वासिभ्यः मतं कर्तुम् अधिकारः। भारतं सैफ चैंपियनशिप प्रतियोगितायाः उपान्त्यचक्रे प्राप्तं। भारतेन क्रीडायाः द्वितीय द्वन्द्वे नेपालः 2-0 पराभूतः। भारतपक्षतः नायकः सुनील छेत्री, नावरेम महेशः च एकम एकम गोलकं साधितवन्तौ। दर्शकाः, वार्तावल्ली कार्यक्रमस्य प्रसारणम् अद्य कार्यक्रमस्य पुनः प्रसारणं प्रातः 7:30 करिष्यते। संस्कृत में टेलीविजन की एकमात्र साप्ताहिक समाचार पत्रिका वार्तावली। न तम हम कामये राज्यम, न मोक्षम न पुनर्भवम, कामये दुख तप्तानाम पाणी नाम आरती नाशनम। प्राचीन ज्ञान, विज्ञान, संस्कृति और विरासत के साथ आधुनिकता का अनूठा संगम। करंट अफेयर्स, खेलकूद, विशिष्ट व्यक्तियों से मुलाकात, और लोकप्रिय फिल्मी गीत संस्कृत में। देखिए वार्तावली शनिवार शाम 6:30, पुनः प्रसारण रविवार सुबह 7:30 सिर्फ डीडी न्यूज पर। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।